सर्वशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवम् देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्याम् हरिहरविरिञ्चादिभिरपि प्रणन्तुम् स्तोतुम् वा कथमकृतपुण्यः प्रभवति तनीयाम् सम्पांसुम् तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनम् शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुभ्यैनम् भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानाम् चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणाम् चिन्तामणिगुणनिका जन्मजलधौ निमग्नानाम् दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुम् दातुम् फलमपि च वाञ्छासमधिकम् शरण्ये लोकानाम् तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजन सौभाग्यजननीम् पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वा नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पम् मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशम् सृणिमपि दधाना करतलैः पुरस्तादास्ताम् नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वाम् धन्याः कतिचन चिदानन्दलहरी महीम् मूलाधारे कमपि मणिपूरे हुतवहम् स्थितम् स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चम् सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वाम् भूमिम् भुजगनिभमध्युष्टवलयम् स्वमात्मानम् कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयम् सौन्दर्यम्
तुहिनगिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीम्। नरम् वर्षीयांसम् नयनविरसम् नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः। सदानन्दा सर्वभूतदया परा रक्ष रक्ष महाबाहो शस्ते नमो नमः। भूतनाद सदा